ओम श्री गणेशाय नमः, ओम श्री सरस्वत्यै नमः, ओम श्री वेदपुरुषाय नमः, ह्री ओं मा गणानान्त्वा गणपतिगु हवामहे, प्रियाणान्त्वा प्रियपतिगु हवामहे, निधीनान्त्वा निधिपतिगु हवामहे, वसो मम अहमजानि गर्भधमा त्वमजासि गर्भधम्मा, गायत्री त्रिष्टुप् जागत्यानुष्टुप् पङ्क्त्या सह बृहत्युष्णीहा काकुप्सूचिभिः शम्यन्तु त्वा विपदाजाश्चतुःपदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमा ऋखयः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्यधीरा अन्वालेभिरेरथ्यो न रश्मीन्न यज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे क्षुधीराः यदपूर्वं यक्षमन्तः प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं मा येन यज्ञस्तायते सप्तहोत तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्नरेचः सामजजोगुखे यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्म्योश्चित्तग्ो सर्पमोतं प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यान्ने नीयतेभिशुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मां सहस्रशिरेखा पुरुखः सहस्राक्षः सहस्रपात स भूमिग्गु सर्पतस्पृत्वात्यतिष्ठदशाङ्गुलं मा पुरुख एवेदग्गु सर्पञ्जद्भूतञ्जच्च भाव्यं मा उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुखा पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत् पुरुखः पादोऽसेहा भवत्पुनः ततो बिक्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुखः सजातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्पहुतः संभृतं बृहदाज्यं मा पशुस्तांश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्पहुतरिचः सामानि जज्ञिरे छन्दाघुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो हजज्ञिरे तस्मात्तस्माज्जाता अजावयः तञ्जज्ञं बर्हिः क्षिप्रौक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुखं व्यदधुः कतिधाभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहू किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहूराजण्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्मुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षग्शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमृद्दिशः श्रोत्रात्तथा लोकाम् अकल्पयन्न यत्पुरुखेण हविखा देवाजिज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः
देवाजिज्ञन्तन्वान अबध्नन् पुरुखं पशुं वा यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभ्युदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्व जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमिश्विनोऽव्यात्तं मा इष्णन्निखाणामुं म इखाण सर्पलोकं म इखाण ॐ मां हरिः ॐ मां आशुः शिशानो बृखभो न भीमो घना घनः क्षोभणश्चर्खणीनां मा संक्रन्दनो निमिख एकवीरः शतघ्नुसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना जुत्कारेण दुश्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वञ्जुधो नर इखुहस्तेन वृषणा स इखुहस्तैः सनिखङ्गिभिर्वशी सग्गुसृष्टा सयुध इन्द्रो गणेन सग्गो सृष्टजित्सोमपाबाहुषर्जुग्रधन्वाप्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रापबाधमानः प्रभञ्जन्सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यविता रथानां बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोविता गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोजसा इमग्ंस जाता अनुवीरयध्वमिन्द्रग्ंसखायो अनुसग्ंरभद्वम् अभिगोत्राणि सहसा गाहमानोदयोऽभीरः शतमन्युरिन्द्रः दुश्यवनः प्रेतनाखाडयुध्योऽस्माकग्ंसेना अवत् प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य वृषणो वरुणस्य राज्ञ आदित्यानां मरुताग्निशर्ध उग्रह्म महामनसाम्भुवनच्यवानां घोखो देवानां जयतामुदस्थात उद्धरेखयमघवन्नायुधान्युत्सत्वानां मामकानां मनाघुसे उद्वृत्रहन् बाजिनां बाजिनान्युद्रथानां जयताञ्जन्तुघोखाः अस्माकमिन्द्रः समृते खुध्वजे खुस्माकञ्जा इखवस्ता जयन्तु अस्माकं पीरा उत्तरे भवन्तु स्मा उदेवा अवताह वेखु अमेखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्धारित्सु शोकैरन्धेना मित्रास्तमसा सचन्तां अवसृष्टा परापतशरभ्ये ब्रह्मसघोषिते
गच्छामित्रान् प्रपद्यस्वमामीखां कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नाधृख्या जथा सथा असौजासेना मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गूहत तमसा पप्रतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राज मृतेनानुवस्ताम् उरोर्बरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु ॐ मा हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधद्यज्ञपतावभिरुतं मा पातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुधाभिराजति उदित्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तञ्जनाम् अनु त्वं वरुण पश्यसि दैव्यावध्वर्जू आगतग्रथेन सूर्यत्वचा मध्वायज्ञगू समञ्जाथे तं प्रत्नथायम्बेनश्चितरं देवानां तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठता तिम्बरिः खदग्गुसवर्भिदं प्रतीचीनं व्रजनन्दो हसेधुनिमाशुञ्जयन्तमनुया सुवर्धसे अयम्बेनश्चोदयत्प्रश्नेगर्भाज्योतिर्जरायुरजसोऽभिमाने इममपाग्नुसङ्गमे सूर्यस्य शिशुन्नभिप्रामतिभिरिहन्ति चितरं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षग्नु सूर्य आत्मा जगतस्थस्थुकश्च आन इडा बृभिदथे सुषस्तिभिश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जादद्यागच्चभृतरहण्णुदगा अभिसूर्य सर्वन्तदिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिक्रेदसि सूर्य विश्वमाभासि रोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्भिततज्ञुसञ्जभार जदेदयुक्तहरितः सधस्थादाद्रात्रिभासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्योरूपं कृणुते द्योरुपस्थे अनन्तमन्यद्रुषदस्यापाजः कृष्णमन्यद्धरितः सम्भरन्ति वण्महौ असि सूर्यबडादित्यमहौ असि महस्ते सतो महिमापनस्य तेद्धा देवमहौ असि बट्सूर्यश्रावसा महौ असि सत्रा देवमहौ असि मह्ना देवानाम सूर्यः पुरोहितोऽभिभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्गुंहसापि प्रेता निरवध्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सवितारथेन देवो जातिभुवनानि पश्यन्न ॐ मा ह्रि ॐ मा ॐ भू ॐ भुवः ॐ स्वः
ओम नमस्ते रुद्रमन्यव उत त इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्र शिवा तनुरघोरापपकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः यामिखुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिर्त्रतां कुरु माहिघ्नुषीः पुरुखं जगत शिवेन पचसा त्वा गिरिशाच्छाब्बदामसि यथा नः सर्वमिज्जगद यक्ष्मघ्नुसुमना असत अध्यवो च दधि वक्ता प्रथमो दैव्योऽभिखग अयोश्च सर्पाञ्जं भयं सर्पाश्च जातु धान्यो धराचीः परासु वा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनघ्नो रुद्रा अभितो दिक्षुसरिताः सहस्रशो वैखाघ्नुहे डईमहे असौ जो वा सर्पति नीलग्रीवोऽभिलोहितः उतैनङ्गोप अदृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्न्योर्ज्याम् याश्च ते हस्त इखवः परात भगवो बप विज्यन् धनुः कपर्दिनोऽभिशल्यो बाणवा उत अनेशन्नस्य ज इखव आभूरस्य निखङ्गधिः जाते हेतिर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वघ्नु सहस्राक्षशते खुधे निशीर्ज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायाना तताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानोऽभीरान्नुद्रभामिनो बधीरेह विक्मन्तः सदमित्वाह वामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्विञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषायभ्याधिनेनानां पतये नमो नमो भावस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै बनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये बारिवस्कृतायौ खधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोघाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नाय तय धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिनाभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनां पतये नमो नमो निचेरवे परिचर
प्रायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रिकाइभ्यो जिघागुसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विक्रन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विध्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रगुहातिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः उलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगायुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशयाय च शिपिविष्टाय च नमो मेढुष्टम यचे खुमते च नमो ह्रस्वाय च बामन यच नमो बृहते च बरखीयसे च नमो वृद्धाय च सवृद्धे च नमोऽघ्र्याय च प्रथम यच नम आशवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः ऊर्भजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्भर्जाय च खल्याय च नमो बन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च शुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च परूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः
कुल्याय च सरस्याय च नमो नादेयाय च वैषन्त याच नमः कूप्याय च वट्याय च नमो वीध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वृख्याय च नमो बात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीम य च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्प्याय च फेन्याय च नमः सिकत्याय च प्रवाज्याय च नमः किग्गूशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम हिरण्याय च प्रापथ्याय च नमो ब्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेश्जाय च नमो हृदज्जाय च निवेक्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पाग्सभ्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्भ्याय च सूर्भ्याय च नमः पर्णाय च पर्णषदाय च नम गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इखुक्रेभ्यो धनुक्रेभ्यश्च वो नमो नमो वहाकिरिकेभ्यो देवानाग्हृदयेभ्यो नमोऽभिचिन्वत्केभ्यो नमोऽभिक्षिणत्केभ्यो नम आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानामेघां पशूनां माभिर्मारोङ्मोचनः किञ्चन ममता इमा रुद्राय तव सेकपर्दिने क्षयद्वीराय प्रभरामहे मतिः जथा शमसद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवातनुः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतृभृणक्तु परित्वेघस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुख्वमीढ्वस्तो कायतनयाय मृडा मे धुष्टम शिव तम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगूहेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असङ्ख्याता सहस्राणि जे रुद्र अधिभूम्याम् ते खाग्नुसहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि एकाघ्नुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवघ्नुरुद्रा उपश्रिताः एकाघ्नुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्पा अधः क्षमाचराः ते खाग्नुसहस्रयोजने वधन्वानि तन्मसि जे वृक्षे खुशक्पिञ्जरा नीलग्रीवाभिलोहिताः
तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि ये भूतानामधिपतयो भिशिखा सहकपर्दिनः तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि ये पथां पथि रक्षया ऐलवृदा आयुर्जुधः तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेकास्तानि खङ्गिणः तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि जेन्ने खुपि विध्यन्ति पात्रे खुपि बतो जनान्न तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि य एतावन्तश्च भूयाग्नुसश्च दिशो रुद्राभितस्थिरे तेखाग्नो सहस्रायो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जेखाम्बरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुग्मोजश्च नो वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः हरिः ॐ माम् भयग्नो सोमभ्रते तव मनस्तनूखु बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्वस्राम्बिकया तञ्जोखसवस्वाहैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमधीमश्जवदेवन्त्र्यम्बकम् यथा नोऽपस्यासस्कारध्याथानः श्रेयासस्कारध्याथानोऽव्यवसायायात भेखजमसि भेखजं गवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनादितो मुक्षीय मामुतः एतत्ते रुद्रावसन्ते न परो मूजवतोतीः अवतत धन्वापि न कावसः कृत्तिवास अहिघ्नुसन्नः शिवोतीः त्र्यायुखञ्जमदग्नेः कश्यपस्यत्र्यायुखं मा यद्देवे कुत्र्यायुखं तन्नो अस्तु त्र्यायुखं मा शिवो नामासि स्वधितस्ते पिता नमस्ते अस्तु मामाहिग्नुषीः निवर्तयाम्यायुखेन्नाद्य यप्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्जाय ॐ मा हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासह्वांश्चाभियुग्वाच भिक्षिपः स्वाहा अग्निग्नो हृदयेन शनिग्नो हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवञ्जघ्ना
शर्वं मातस्नाभ्यामीशानं मन्युनामः देवमन्तः परिषव्येनोग्रं देवं पानिष्ठूना वासिष्ठानुः शिङ्गिनिकोश्याभ्यां मा उग्रल्लोहितेन मित्रज्ञो सौभृत्येन रुद्रं दौर्भृत्येन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यज्ञो रुद्रस्यान्तः पार्श्वं मह देवस्य जागृच्छर्भस्य बलिष्ठोः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा माग्गुसेभ्यः स्वाहा माग्गुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा प्रायासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निःकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्याग्नु स्वाहा ॐ मा हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयातिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे यज्ञेन कल्पन्तां माम् ओजश्च मे सहश्च म आत्मा च मे तनोश्च मे शर्म च मे बर्म च मेऽङ्गानि च मे स्थीनि च मे परोगुखि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्तां माम् जैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे परिमा च मे प्रथिमा च मे परिघिमा च मे द्रघिमा च मे वृद्धञ्च मे वृद्धिश्च मे यज्ञेन कल्पन्तां माम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे यज्ञेन कल्पन्तां मा ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे न मयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदिनञ्च मे यज्ञेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे यज्ञेन कल्पन्तां मा
चंच मे मयश्च मे प्रियंच मेनु कामश्च मे सौमनसश्च मे भगश्च मे द्रविडंच मे भद्रंच मे श्रेयश्च मे बसीयश्च मे जशश्च मे जज्ञेन कल्पन्ताम् माम् ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे ऋतंच मे मधुच मे सघ्युश्च मे सपीतिश्च मे कृखिश्च मे भृष्टिश्च मे चैत्रंच म औद्भिदियंच मे यज्ञेन कल्पन्ताम् माम् रायश्च मे रायश्च मे पुष्टंच मे पुष्टिश्च मे बिभुच मे प्रभुच मे पूर्णंच मे पूर्णतरंच मे कुयवंच मे क्षितंच मेऽन्नंच मे क्षुच्च मे यज्ञेन कल्पन्ताम् मा वित्तंच मे वेद्यंच मे भूतंच मे भविष्यच्च मे सुगंच मे सुपथ्यंच म अरिद्धंच म अरिद्धिश्च मे क्लिप्तंच मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् मा ब्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् माम् अस्मा च मे मृत्तिका च मे गिरायश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे यज्ञेन कल्पन्ताम् माम् अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे यज्ञेन कल्पन्ताम् मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्याच मे गतिश्च मे यज्ञेन कल्पन्ताम् मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् मा पृथिवी च म इन्द्रश्च मेऽन्तरिक्षञ्च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मा अग्नोऽशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपाग्नुषुश्च मेऽन्तर्जामश्च म ऐन्द्राव यवश्च मे मैत्रा वरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् मा आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निःकैवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हरियोजनश्च मे यज्ञेन कल्पन्ताम् माम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च म आध्वनीयश्च मे भेजश्च मे बर्हिश्च मे वभृथश्च मे स्वगाकारश्च मे यज्ञेन कल्पन्ताम् माम् अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः शुक्वरयो दिशश्च मे यज्ञेन कल्पन्ताम् माम् व्रतञ्च म ऋतवश्च मे तपश्च मे संवत्सरश्च मेहो रात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् मा
एक च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयो दश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविघ्नशतिश्च म एकविघ्नशतिश्च मे त्रयो विघ्नशतिश्च मे त्रयो विघ्नशतिश्च मे पञ्चविघ्नशतिश्च मे पञ्चविघ्नशतिश्च मे सप्तविघ्नशतिश्च मे सप्तविघ्नशतिश्च मे नवविघ्नशतिश्च मे नवविघ्नशतिश्च म एकत्रिघ्नशतिश्च म एकत्रिघ्नशतिश्च मे त्रयस्त्रिघ्नशतिश्च मे यज्ञेन कल्पन्तमान् चतस्रश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विघ्नशतिश्च मे विघ्नशतिश्च मे चतुर्विघ्नशतिश्च मे चतुर्विघ्नशतिश्च मेष्टाविघ्नशतिश्च मेष्टाविघ्नशतिश्च मे द्वादृघ्नशतिश्च मे द्वादृघ्नशतिश्च मे कर्तृघ्नशतिश्च मे कर्तृघ्नशतिश्च मे चत्वारिघ्नशतिश्च मे चत्वारिघ्नशतिश्च मे चतुश्चत्वारिघ्नशतिश्च मे चतुश्चत्वारिघ्नशतिश्च मेष्टा चत्वारिघ्नशतिश्च मे यज्ञेन कल्पन्तं माम् त्रयश्च मे त्र्यवी च मे द्वित्यवार्च मे द्वित्यौहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवार्च मे तुर्जौहि च मे यज्ञेन कल्पन्तं माम् पष्ठवाच्च मे पष्ठौहि च म उक्षा च मे भाष च म रेखाभश्च मे बेहच्च मे नट्वांश्च मे धेनुश्च मे यज्ञेन कल्पन्तं माम् बाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा हर्पतये स्वाहान्हे मुग्धाय स्वाहा मुग्धाय पैनग्गु शिनाय स्वाहा बिनग्गु शिनान्त्याय न यस्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराण्मित्राय जन्तासि जमन ऊर्जे त्वा बृष्ट्यै त्वा प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पताग्गुश्रोत्रं जज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां ब्रह्म यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पताग्निस्वर्यज्ञेन कल्पतां पृष्ठन् यज्ञेन कल्पताञ्जज्ञो यज्ञेन कल्पतां मा स्तोमश्च जाजुश्च अरिक्षसाम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृत अभूम प्रजापतेः प्रजा अभूम भेट् स्वाहा ॐ मा हरिः ॐ मा ऋचं पाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागो जहासहौ जो मयि प्राणापानौ जन्मेच्छिद्रं चक्षुखो हृदयस्य मनसो वातित्रिण्णं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कयानश्चित्र आभुवदूते सदा वृधः सखा कया शचिष्ठया वृता कस्त्वा सद्यो मदानां मग्नो हिष्ठो मत्सदन्धसः दृढा चिदारुजे वसो अभिखुणः सखीनामविता जरित्रेणाम् शतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुक्पदे
शन्नो मित्रः शम्भरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो पातः पवताग्गु शन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शग्गुरात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणारातभ्या शन्न इन्द्रापूखणापाजसातौ शमिन्द्रा सोम सुविताय शञ्जोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नः स्योना पृथिविनो भवानृक्षरा निवेशनि यच्छा नः शर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वह शिवतमोरसस्तस्य भाजयते हनः उशतिरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षग्नु शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्गुह मा मित्रस्य मा चक्षुः सर्वाणि भूतानि समीक्षन्तां मां मित्रस्याहं चक्षुः सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुः समीक्षामहे धृते दृग्गुह मा ज्योक्ते सन्दृशि जिव्या संज्योक्ते सन्दृशि जिव्यासं मा नमस्ते हरसे शोचिके नमस्ते अस्त्वर्चिके अन्यौस्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यग्नु शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजं च भयं दुःख्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतघ्नो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाहास्याम शरदः शतं भूयश्च शरदः शतात ॐ ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओखधीखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् विष्णोरराटमसि विष्णोः श्नप्त्रेस्थो विष्णोः स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता
ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यः तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम् शिवो नामासि स्वाधीतिस्ते पिता नामस्ते अस्तु माम हिग्गूंसीः निवर्तायाम्यायुखेन्नाद्याय प्रजनन याराय स्पोघाय सुप्रजास्त्वाय सुवीर्जाय विश्वानि देवसवितर्दुरितानि परासुवा यद्भद्रं तन्न आसुवा द्यौः शान्तिरन्तरिक्षग्ो शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखाम्ब एखभेदानाग्रासो जत्साम सर्वेखामे वैनामे तद्वेदानाग्रासेनाभि किञ्चति ॐ शान्तिश्शान्तिश्शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।